इदं श्री खण्डचन्दनम् ॐ रतन स्वयं देव्या प्रकाशितं तद्ज्ञानं नाभागे शुभं देवी अस्तु। तज्ज्ञान महाभागे देवी शुभं देवी नमस्ते। इदं रक्तचन्दनम् इदं रक्तानुरं देवी स्वयं देव्या प्रकाशितं तद्ज्ञान महाभाग्ये शुभं देवी नमस्ते। रक्तचन्दनं तद्ज्ञान महाभागे शुभं देवी नमस्ते। वही दो टॉफी भी किसी के सबसे ऊपर वाले दौर में मेरा ही है, खा लेंगे दोनों। ठीक है, उधर करना। सर्वसाध्वीनां भूषणाय विनिर्मितं ज्ञान देवर्दे देवी भूषाणि भूषणानि पर्यच्छामि। इदं सिन्दूराभरणम् ॐ भगवती श्री सरस्वती नमः। ॐ अक्षतं ब्रह्मानन्दितं सर्वभूतानां ग्रामं वर्धे शिवम्। इदमक्षतम् ॐ भगवती श्री सरस्वत्यै नमः। ॐ पुष्पमनोहरं दिव्यं दिव्यां सुगन्धं देवी निर्वतं हृदयमद्वृद्धि महाभाग्यं देवी तत्र एतानि पुष्पाणि ॐ अमृतं ॐ श्री सरस्वती एतानि पुष्पाणि श्री सरस्वती भगवती देवी नमः। इदं देवालयं तूने बोला नहीं, तुमने से तो बोला सरस्वती भगवती देवी नमः। यही है। कितने फोन लेके बैठे हो? वीडियो बोल गया। इदं पुष्पमाल्यम् ॐ वनस्पति रसो ॐ श्री भिक्षं ॐ सूत्रं कथितं माल्यं नानापुष्पसमन्वितं श्रीयुक्तं सुमनोहारि क्रियां परमेश्वरी इदं पुष्पमाल्यम् ॐ भगवती ॐ वनस्पति रसो दिव्यो गन्धादि सुमनोरम मया निवेदितो भक्त्या कैमरा ये तीसरा किसका? ऐसा धूप ओम वनस्पति टीका लगाना है सबको। अग्नि ज्योति रवि ज्योतिर्दास ज्योति से ज्योतिषा ज्योतिषामुत्तमो देवी दीपोऽयं यतां एष दीपः ॐ भगवती श्री सरस्वत्यै नमः। ऐसा दीपा ओम श्री सरस्वती नमः। ओम परमानंद स्वाभाविक परिपूर्ण दिगंबरम ज्ञान सागर विद्या सहितम ओम मोदकम सुस्वादम। थोड़े देर अंकल जावा के पास भगवती श्री लक्ष्मी। जो बोले सेम टू सेम बोलना, ठीक है? जो लिखा है वो सेम टू सेम। श्री लक्ष्मी मत ओम श्री भगवती लक्ष्मी लक्ष्मी पुष्पांजलि ओम भगवती श्री लक्ष्मी नमः। भगवती श्री लक्ष्मी गणेशाय नमः। ओम श्री गणेशाय नमः। ओम श्री गणेशाय ये किसका है? मुझे कैसे याद है? किसका? मेरा। कौन कौन किताब और कौन लगाएगा?